अस्तु, यथाक्रमं वयं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्तु, सर्वेभ्यः स्वागतम् अस्मिन् वर्गे। अद्य वयं अस्माभिः पठितानां सर्वेषामपि सन्धीनां विसर्गसन्धीनां मिश्रित अभ्यासं कुर्मः, अपि च पुनर् अवलोकनं कुर्मः अस्मिन् वर्गे। अस्तु, तस्मात् पूर्वम् अहम् एकं सञ्चिकां निर्मितवान् अस्मि। अहं स्क्रीन् शेर् करोमि, कृत्वा दर्शयामि। अस्तु, भवन्तः द्रष्टुं शक्नुवन्ति वा मम दृश्यम्? आम्। अस्तु, अस्तु, अत्र अस्माकं फोल्डर् अस्ति, मालती इत्यस्य निमित्तम् एकं फोल्डर् अस्ति गूगल ड्रैव मध्ये। कथं तत्र गन्तव्यम् इति चेत् आस्क मालती 1 bit.ly आस्क मालती 1 अत्र गच्छन्ति चेत् अस्तु, क्लास नोट्स अस्ति, अत्र क्लास रिसोर्सेस् इति, तत्र गच्छन्तु। तत्र गत्वा क्लास मेटीरियल्स् इति सञ्चिका, तत्र मालती इति सञ्चिका, अत्र नूतनम् अहम् एकम् अत्र आरोपितवान् अस्मि, व्यञ्जनसन्धयः इति। अत्र अस्मिन् पत्रिकायाम्, अस्यां पत्रिकायां सर्वेषामपि व्यञ्जनसन्धीनाम्, अस्तु सर्वेषाम् इति नास्ति, परन्तु अस्माकं कृते ये ये सन्धयः अपेक्षिताः सन्ति तेषां सर्वेषां विवरणानि अत्र अहं सङ्गृहीतवान्। सन्धेः नाम किं, तस्य पूर्वनिमित्तं किं, स्थानी किं, परनिमित्तं किं, कार्यं किं, कार्यम् इत्युक्ते आदेशः वा आगमः वा लोपः वा, उदाहरणानि, अपि च टिप्पण्यः। टिप्पणी नाम नोट्स्, किमपि विशेषणं विशिष्ट अंशः अस्ति चेत् टिप्पण्यां स्थापितवान्। अस्तु, एवम् अत्र सन्ति। इदानीं प्रत्येकं सन्धेः किञ्चित् पुनरवलोकनं कुर्मः। अहम् एतत् किञ्चित् बृहतीकरोमि। भवन्तः अपि अत्र गत्वा द्रष्टुं शक्नुवन्ति। अत्र पुनः अहं वदामि, bit.ly ask malati 1 इत्यत्र गत्वा 1 minute, I'll just note it down. वस्तुतः अस्माकं वाट्साप् गणे ग्रुप् डिस्क्रिप्शन् मध्ये आसीत्, परन्तु इदानीम् अस्माकं गणः सिग्नल् मध्ये अस्ति। अहम् अत्रापि प्रेषयामि। Please send it there. Okay. अस्तु, एकनिमिषम्। अस्तु, अहं प्रेषितवान्। तत्र गत्वा भवन्तः क्लास् रिसोर्सेस् इत्यत्र गत्वा सञ्चिकां प्राप्तुं शक्नुवन्ति। इदानीं वयं क्रमशः किञ्चित् पुनरवलोकनं कुर्मः एतस्य। अत्र अहं कथं समीकृतवान्, how I have arranged this is I have arranged batches of related sandhis. वयं
ज्ञातवन्तः जष्ट्व चर्त्व श्चुत्व अपि च ष्टुत्व सन्धयः प्रायः परस्परं सम्बन्धः भवति। अस्तु, सर्वेषामपि परस्परसम्बन्धः भवति, परन्तु विशेषतया एतेषां चतुर्णां सन्धीनां सम्बन्धः। तदनन्तरं चत्वसन्धिः इति अस्ति। अनुस्वार अनुनासिक सन्धि, पूर्वसवर्ण परसवर्ण सन्धि, अपि च नमुडागम सन्धिः इति अहं अत्र स्थापितवान्। तदनन्तरं केचन सन्धयः पाठ्यक्रमे न सन्ति। उदाहरणं सत्त्वसन्धिः, तुगागमसन्धिः, तोर्लि इति। परन्तु ते सर्वे बहुत्र दृश्यन्ते, बहुधा दृश्यन्ते। अतः तस्यापि तेषामपि उदाहरणानि पश्यामः। तदेव कुर्मः। अस्तु, इदानीं क्रमशः वयं गच्छामः। अहमेव पठामि, भवतां प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। अस्तु, प्रथमम् अस्ति जष्ट्वसन्धिः। भवन्तः सम्यक् द्रष्टुं शक्नुवन्ति वा? अस्तु, अत्र जष्ट्वसन्धिः भवन्तः जानन्ति। जश् नाम साफ्ट्, तृतीयवर्ग तृतीयाः इति ते आदेशरूपेण आगच्छन्ति। दिस् इस् अ साफ्ट् सन्धि। if the end letter if the following letter is a soft letter, then the sthani also becomes soft. Idanim soft mridu vyanjanam nama hash iti. Tri varga tritiyaha chaturtaha panchamaha अपि च यारा लावा एते सर्वे सॉफ्ट मृदु व्यञ्जनानि सन्ति। अपि च स्वराः अपि मृदु इति उच्यन्ते। अतः अश् इति प्रत्याहारेण सर्वानपि मृदु वर्णान् गृहीताः भवन्ति। अस्तु, अश् इति प्रत्याहारः। तर्हि अत्र विशेषः अस्ति। अस्तु, स्थानी इत्युक्ते किमपि भवेत्। वर्ग अत्र उदाहरणम् अस्ति अच् प्लस् अन्तः। अत्र अ इति मृदु अस्ति, स्वरः अस्ति, अतः मृदु। तर्हि च इति हार्ड् अस्ति, कर्कशव्यञ्जनं। तस्मिन् स्थाने तद्वर्गस्य तृतीयव्यञ्जनं इट् बिकम्स् साफ्ट्। अच् प्लस् अन्तः अजन्तः। वाक् व्यवहारः, वाग् व्यवहारः। अपि च विशेषरूपम् अस्ति, शकारस्य स्थाने डकारः आगच्छति। एतदपि एतस्मिन् सन्धौ बद्धः अस्ति। शश् प्लस् आननः षडाननः इति। So this is the जष्ट्व सन्धि। अनन्तरं चर्त्व सन्धि। What is that written? Adeshaha u. What is that? Today's column. उ इति नास्ति। त्रि नाम वर्ग तृतीय व्यञ्जनं। ज ब ग ड द इति। तदेव जश् इति तदेव। चर्त्वसन्धिः। अनन्तरं चर्त्वसन्धिः नाम रिवर्स् आफ् जष्ट्वसन्धिः। दिस् इस् साफ्ट् सन्धि। चर्त्वसन्धि इस् हार्ड् सन्धि। अतः when the following letter is hard, then this letter, the sthani, also becomes hard iti. उदाहरणार्थं अस्तु, दिग् इति नास्ति, दिग् दिग्। एकनिमिषम्। दिग् प्लस् पालः, दिक् पालः। प इति, so the कर्कश कर् व्यञ्जनं नाम 1 2 प्लस् श श स
तत्सर्वं खर् अतः प इस् द फस्ट् वर्ग प्रथम अक्षरः अतः तस्मात् पूर्वं स्थितस्य मृदुव्यञ्जनस्य अपि कर्कशव्यञ्जनम् आदेशरूपेण आगच्छति अतः गकारस्य स्थाने ककारः आगच्छति दिक् पालः अनुष्टुब् छन्दः अत्र छकारः पुनः कर्कशव्यञ्जनं हार्ड् कान्सोनेण्ट् अस्ति अतः तस्मात् पूर्वमपि स्थितस्य वर्णस्य स्थाने हार्ड् कान्सोनेण्ट् आदेशरूपेण आगच्छति अनुष्टुप् छन्दः इति वर्ग प्रथमः आदेशरूपेण आगच्छति इति नियमः एतद् वयं जानीमः अतः जष्ट्वसन्धिः चर्त्वसन्धिः तदनन्तरं श्चुत्वसन्धिः श्चु नाम शकारः अपि च चवर्गः चु नाम चवर्गः पूर्वनिमित्तमपि भवेत् परनिमित्तमपि भवेत् स्थानी अस्ति स्तोः स्तु इति सकारः अपि च तवर्गः so this is a conversion of tavarga to chavarga एवम् अपि च सकार टु शकार अत्र उदाहरणानि सन्ति मृत् प्लस शकटिका अत्र पश्यन्ति चेत् takara tavarga gets converted to chavarga atra mrit becomes mrich एवम् अत्र परनिमित्तम् अस्ति शकारः परनिमित्तम् अस्ति शकारः it can the paranimitam can be chavarga or sha the adeshah is also chavarga अथवा sha अतः मृच्छ शकटिका इति भवति रामस् छात्रः becomes रामश् छात्रः अत्र sakarah sakarasya sthane this is not tavarga to chavarga but it is sakara to shakara sakara to shakara ramash chhatrah api cha atra purva nimittasya udaharanam asti purva nimittam nama the jakara astu the atra nakarah asti nakarah is belonging to tavarga parantu tasmat purvam atra purva nimittam asti chavarge jakarah purva nimittam asti yaj plus nah yajnah this na becomes the chavargasya kramashah anunasika varnah yaj पंच इत्यत्र यत् तद् अतः यज्ञः इति रूपं जायते अस्तु एतदस्ति श्चुत्वसन्धिः अपि च ष्टुत्वसन्धिः प्रश्नः वा अस्तु अनन्तरं ष्टुत्वसन्धिः श्चुत्वसन्धेन सदृशः सन्धिः सिमिलर टू श्चुत्वसन्धिः अत्र the only difference is the same sthani tavarga athava sakara parantu the purva nimittam paranimittam and adesha becomes tavarga athava shakarah instead of chavarga athava shakarah atra udaharanam asti brihat plus tika iti atra takarah tavargah asti tavargasya sthane tavargah adesha rupena atha brihat tika iti bhavati अपि च इतोपि एकम् उदाहरणमस्ति यत्र पूर्वनिमित्तम् अत्र परनिमित्तं भवन्तः जानन्ति अत्र टी इति टवर्गः परनिमित्तरूपेण आगच्छति अत्र पूर्वनिमित्तरूपेण शकारः आगच्छति पूर्वनिमित्तम् अत्र भवन्तः द्रष्टुं शक्नुवन्ति पूर्वनिमित्तम् इस् टवर्ग और शकार परनिमित्तम् इस् आल्सो टवर्ग और शकार and the adesha is also tavarga athava shakara atah atra tavargah sthani akrish plus tah tavargasya sthane tavargah agacchati atah yatah purva nimittam shakarah akrishtah iti
So this kind of manipulation is very, very common in kta pratyaya. Idanim kta pratyamapi vayam patitavantah. Udaharanartham nash plus taha. Astu atra vastutah nash evam bhavati. Nash plus taha nash taha evam. So the kta pratyasya takara changes to takara due to the shtutva sandhihi. Evam. Astu. Yete चत्वारः सन्धयः क्रमशः नियमान् पालयित्वा रूपाणि सिद्ध्यन्ति. इदानीम् उदाहरणं the rules may be need to be applied in sequence. एतद् वयं जानीमः. सत् प्लस् चित्, सद् प्लस् चित्, सज् प्लस् चित्, अन्ते सच्चित् iti rupam siddhyati. So all the sandhis may need to be applied one by one in this order to get some final form. The same holds for all the sandhis in this list. Nothing is in isolation, everything works together with everything else. Anantaram asti chatva sandhihi. Chatva sandhihi ityasya udaharanam asti vak plus sharah astu. Chatvam nama chakaraha आदेश रूपेण आगच्छति. वाक् प्लस शरः वाक् छरः. तच् प्लस शिवः becomes तच्छिवः. अत्र shakarah shakara, the shakara gets replaced by chakara. Instead of sharaha it becomes charaha. Instead of shivaha it becomes chivaha. Kada ityukte when it is followed by swaraha atava yara lava atava nyam, the pratyaharas iti chintayitum shaknuvanti. Don't worry about this particular thing. It is very natural. When you know, you will know to apply this. Atrapi pashyanti chete touch plus shivaha. Vastutaha this touch was tat shivaha. Tadanantaram tad shivaha. Taj shivaha. Tach shivaha. Tad anantaram chatva sandhihi tach shivaha. Tach shivaha iti. Ataha सर्वेषां सन्धीनां नियमाः क्रमेण प्रवर्तन्ते. They apply in order. अस्तु. एषः सन्धिः विकल्पसन्धिः. So you can write it as तच्छिवः अथवा तच्छिवः अपि सम्यक्. यद्यपि rare रूपम् अस्ति. You very rarely see तच्छिवः, you see तच्छिवः एव. परन्तु एतदपि सम्यक् एव. विकल्पसन्धिः. अस्तु. अग्रे द्वौ सन्धि स्तः. तौ अनुस्वार अनुनासिक सन्धि. अत्र अनुस्वार सन्धिः अनुस्वार इति वयं जानीमः. अत्र the dot that you keep on top of the akshara saha asti anuswaraha. Anuswaraha has a special way to pronounce it. Idanim vayam makaram iva vadamaha, parantu vedaha asti. There is a difference between the makara and the anuswara. It depends on the parampara, how it is different. You learn it directly from a teacher. Kechana vadanti, you have to, instead of closing the lips, you have to close the teeth. Anye vadanti nasikaya uchyate iti. Tat sarvam anyatra drashtum shaknuvanti. That is a separate chapter entirely called Shiksha Shastra. There it is taught how to pronounce all of these. Parantu asmakam krite atra kim avadheyam ityukte atra anuswara sandhihi ityatra wherever there is makara followed by vyanjana,
then the makara gets replaced by the anuswara. Ramam plus vande becomes Ramam vande. Atra प्रायः भवन्तः लेखननियमः इति तथा कुत्रापि पठितवन्तः स्युः. अस्तु. अपि च anuswara is the dot on top. Anunasika is anything you pronounce with the nose. Predominantly varga panchama varnaha anunasika varnaha santi. In addition, there are anunasika forms of many swaras as well as yara lava kshamyatam ya lava iti sarvam. Astu. So atra niyamah asti अस्तु उदाहरणमस्ति वाग् प्लस मूलं becomes वाङ् मूलम्. अत्र अनुनासिकवर्णः परतः अस्ति चेत् the previous varna also becomes an anunasika varna. If it is a vargiya vyanjanam, tat vargiya vyanjanasya panchama varnah anunasika rupena agachati. So if it is vag, atra kavargasya nakaraha agachati adesha rupena. Parantu if it is अस्तु अस्तु एतद् इदानीं पर्याप्तम्. अनुनासिक वर्गीय व्यञ्जनम् अनुनासिकः पञ्चमः वर्णः आदेशरूपेण आगच्छति वाग् प्लस् मूलं वाङ् मूलम् इति. एवम् एषः अनुनासिकसन्धिः. तदनन्तरम् इदानीं सन्धि इतोपि सन्धिद्वयम् अस्ति. पूर्वसवर्णसन्धिः परसवर्णसन्धिः. The Parasavarna Sandhi is actually very similar to Anunasika Sandhi. Atra, this also deals with Anunasika. Atra kim uchyate, when the Anuswara is astu atra Anuswara is the sthani and the vargiya vyanjana atava yara la is the paranimittam. Whenever anuswara is followed by any vyanjanam, tarhi anuswarasya sthane anunasikaha agachati. So the parasavarna, so this anuswara is replaced by the parasavarna. So the term savarna means similar sounding. It is there is a technical definition of it based on various factors like the uchcharana sthanam, vakya prayatnaha, abhyantara prayatnaha. Etat sarvam nyatva ekasya kaha savarnaha iti vaktum shaknumaha. But again, that is all Siksha Shastram. We won't go into much detail. Parantu atra anuswaraha asti. Nam iti anuswaraha asti. Dati iti asti. So whenever the anuswara is followed by a vargiya vyanjanam, then tat vargiya vyanjanasya savarnaha anunasika savarnaha adesha rupena agachati. So again it becomes nandati. It becomes nandati. Atra sam yamaha, another example. Atra yakaraha agachati. So the anuswara is replaced by the savarna of the anunasika, which is the anunasika yakaraha. Sanyamaha iti bhavati. Samlapaha sallapaha iti uchyate. Astu. Etade parasavarna sandhihi. The parasavarna meaning the para varnaha, paravarnaha dakaraha asti. Tasya astu. The savarna of the of anunasika in the para
associated with the Paravarna. So in the case of Dakara, it will be the tat vargasya Panchama Varnaha. In the case of Yakara, it will be the Anunasika Yakaraha, Sanunasika Yakaraha. Evam Vakaraha, Va, Lakaraha, La, iti. Etat sarvam. Astu. Anantaram asti Purva Savarna. So this is the this follows a Purva astu. Atra Purva Nimittam asti. Purva Nimittam Kimapi Vargiya Vyanjanam, just like this one. Parantu Hakaraha iti stani. Hakaraha stani hi asti chete. Tasmat Purva Varnasya, the Tasya Kim Parasavarnaha. So in the case of Hakara, the Para Shamita Purva Savarnaha, the Savarnaha is the fourth letter of the corresponding Varga, because it is the closest in pronunciation. Ataha Vanig plus Hasati, Vanig Ghasati iti. Hakarasya stane Ghakaraha Adesha Rupena. Tad plus Hitam, Tad Dhitam. Atra Dhakaraha, Tad Dhitam iti. Yesha hapi vikalpa santihi. So you can say Tadhitam. Parantu prayaha Tadhitam ityeva vayam shrunumaha. Atra itopi asti. The rules have to be applied in sequence. Idanim vayam tat plus hitam iti vadamah chete. Tat plus hitam. This becomes tad plus hitam. Anantaram tad dhitam. Iti rupam siddhati. Tad dhitam. अतः पुनः क्रमशः नियमान् पालयामः. अस्तु. पूर्वसवर्ण परसवर्ण. अन्तिमः सन्धिः अस्ति ngमुडागम सन्धिः. So all of the previous sandhis were adesha sandhihi. Atra agama sandhihi. Atra ngam ityukte nga ma nga na na nyama ngana nam iti asti kila pratyaharaha. Tatra na api cha na iti varnatrayam asti. Tasmat tatra purva nimittam asti hrasvaswaraha. Agamaha punaha ngam. Saha eva agamaha. Ataha tasmin iti. Before the nakara is a hrasvaswara. Hrasvaswara ikaraha asti. Ataha the same nakara punaha agachati. Tasmin niti iti. Sugan ishaha. Atrapi pashyantu purva nimittam hrasvaswaraha akaraha sug an iti. Sugannishaha. Punaha ekaha nakaraha adesha rupena agachati. Evam. Apicha kechana bahutra upayuktaha sandayaha vyanjana sandayaha santi. Kinchit vayam pashyamaha. Torli iti ekaha sandhihi asti. Aham niyaman sarvan na vadami parantu bhavantah drishtva jananti eva. Atra takarasya stane lakaraha agachati. Paranimittam lakaraha bhavet. Tat plus lasati tallasati iti. So the takarasya stane adeshaha lakaraha iti. Tad ekaha sandhihi. Apicha sattva sandhihi. So the sattva sandhihi is found in several places. Idanim vayam chit chana prayogam janimaha kila. Chit chana. So atra किम अंतिमं रूपं किम इत्येव जानन्तु. कथं नियमाः प्रवर्तन्ते इति इदानीं चिन्ता मास्तु. परन्तु कान् प्लस् चन अत्र
कः कौ के कं कौ कान् इति द्वितीया विभक्ति बहुवचनम् अस्ति किल तस्मात् चन इति प्रत्ययः योज्यते चेत् कांश्चन इति रूपं सिद्ध्यति वस्तुतः अत्र अनुनासिकः अस्तु भवेत् अस्तु कांश्चन इतोपि एकम् उदाहरणमस्ति अत्र कस्मिन् प्लस् चित् ईक्वल्स् कस्मिंश्चित् अथवा कस्मिंश्चन किमपि कांश्चित् तथा सो एवं सत्त्वसन्धिः इति उच्यते किमर्थं सत्त्वसन्धिः इत्युक्ते अत्र सकारः आगच्छति आदेशरूपेण आगच्छति सः सकारः श्चुत्वसन्धेः कारणात् शकारः भवति अन्तिमं रूपमस्ति कांश्चन इति तत्सर्वम् इदानीं चिन्तां मा कुर्वन्तु सत्त्वसन्धिः अन्तिममस्ति तुगागमसन्धिः अत्र तकारः आगमः तकारः अस्तु तवर्गः आगमः इति चिन्तयितुं शक्नुमः वृक्ष प्लस् छाया वृक्षच्छाया इति अत्र भवति वस्तुतः the takara comes in vrikshat chaya tad anantaram schutva sandehe karanat vrikshat chaya iti bhavati astu etadapi bhavantah drashtum shaknuvanti atah aham atra sangrihitavan there are still more visarga sandeyah but they are somewhat rarely used so we don't need to discuss them atah एवं भवन्तः मनसि स्थापयन्तु several sandhis may need to be applied in sequence to get the final form several sandhis may need to be applied एवं एतद् मनसि स्थापयन्तु it may not be that we directly get the form by application of one sandhi we may have to apply one sandhi after another एवं कृत्वा कृत्वा अन्तिमं रूपं सिद्ध्यति एतद् अस्तु परन्तु in the shiksha pustakam they have not mentioned any order of application of sandhi or steps in the sandhi they just give some a plus b equals c tavadeva parantu asmakam avagamanartham aham etad vadami so in the shiksha pustakam they will not give tat plus shivah they will only give tach plus shivah yatah ekasmin astu ekena niyamena ekena kramena tat shivah iti jayate if they give tat plus shivah then we have to first apply jashta sandhi then we have to apply chutva sandhi tad anantaram chatva sandhi iti atah tata अस्माकं परीक्षायां न आगच्छति प्रायः अस्तु अत्र एतावत् पर्यन्तं प्रश्नाः सन्ति वा कस्मिन्नपि सन्धौ महोदय एकः प्रश्नः अस्ति अनुस्वार सन्धेः प्रयोगात् परं परसवर्णस्य प्रयोगं कर्तुं शक्नुमः वा रामं वन्दे इति अस्ति खलु अत्र रामं वन्दे इति अस्ति पूर्वं तदनन्तरं रामम् इति अनुस्वारेण सह रामं वन्दे इति परिवर्तयति तदनन्तरं परसवर्णस्य प्रयोगं भवितुम् अर्हति वा रामं वन्दते इति भवेत् it can be there परन्तु अत्र अस्तु अनुस्वारः पदान्ते अस्ति चेत् विकल्पसन्धिः so the parasvarna sandhi is optional when the first letter is a padam padante asti chet padante anuswarah asti chet atah
त्वं प्लस कृष्णः यथा भवान् उक्तवान् रामं प्लस वन्दे त्वं प्लस कृष्णः इट कैन बी त्वं कृष्णः अथवा त्वं कृष्णः द्वयमपि सम्यक् अतः रामं वन्दे कैन रिमेन एस् रामं वन्दे अथवा अस्तु अथवा आम् आम् तदपि भवेत् एव दट् आल्सो कैन हैपन सत्यम् उत्तमम् धन्यवादः महोदय रामं वन्दे तथापि भवेत् परन्तु प्रायः तथा न दृश्यते अस्तु अहं न जानामि किमर्थम् अस्तु उदाहरणं दृष्ट्वा एव प्रश्नः उत्पन्नः अस्तु अस्तु उत्तमम् महोदय एतत् सञ्चिका एक्सेस् कर्तुं न शक्यते एवं वा रिक्वेस्ट् एक्सेस् रिक्वेस्ट् एक्सेस् अस्तु तर्हि अहं किं करोमि कथमहम् अत्र पर्मिशन्स् कुत्र सन्ति शेर् कृत्वा मां न पृच्छन्ति तथा प्रायः केवलं भगिन्याः एव क्लेशः अस्ति भवेत् so if you are part of the Ask Malati one Google group you have to log in into the account that is part of this Ask Malati one and that group has view access to all of this अतः प्रायः भवती log in कुर्यात् तदनन्तरम् अनुमतिः भवति इति अस्तु महोदय अनन्तरं प्रयत्नं करोमि अस्तु धन्यवादः अस्तु इतोपि प्रश्नाः सन्ति वा अत्र अतः शिक्षापुस्तके 10 सन्धयः सन्ति जष्ट्व चर्त्व श्चुत्व ष्टुत्व अपि च छत्व अनुस्वार अनुनासिक पूर्वसवर्ण परसवर्ण गमुडागम एते 10 सन्धयः शिक्षापुस्तके सन्ति अस्माकं परीक्षा निमित्तं एते पर्याप्ताः भवन्ति अस्तु इदानीम् अभ्यासान् कुर्मः मिश्रित अभ्यासान् कुर्मः अस्माकं येषां समीपे शिक्षापुस्तकम् अस्ति ते अत्र गन्तुम् अर्हन्ति पञ्चमः अध्यायः पञ्चमे अध्याये मिश्रित अभ्यासः अस्ति सो मिक्स्ड एक्सरसाइज एतत् इदानीं वयं कुर्मः क्रमशः गच्छामः अस्तु इदानीं वेङ्कटरामन् महोदय भवान् कृपया आरम्भं करोति वा अत्र प्रथमम् न श्रूयते किमपि अहं करोमि इति विभज्यं करणीयम् अहं करोमि इङ् स्थाने मकारः आगच्छति अहं इति अनुनासिकस्थाने अहं बिन्दु अनुस्वारः आगच्छति अहं करोति करोमि कः सन्धिः इति वक्तुं शक्नुमः एतत् अनुस्वार सन्धिः वस्तुतः अत्र परसवर्णसन्धिः अस्ति अत्र त्वं कृष्णः बिकम्स् त्वं कृष्णः एवं इट् इस् परसवर्ण and atra anunasika sandhi applies only when the panchama astu atra the kim paranimittam should be anunasika
only then anunasika sandhi applies. Atra aham karomi kakarah eva asti. Atah parasavarna sandhi. Even though satyam, even though the end result is the same, that is the vyanjana gets replaced by the corresponding anunasika. Atra tvam becomes twang, nakarah agachati. Tatapi atra the second the paranimittam is not the fifth letter. So technically it is the parasavarna sandhi, not the anunasika sandhi. Parantu sadrishah eva. So these two sandhis are very very similar. Chinta mastu. Uttamam. Dhanyavadah. Idanim agre Hema Mahodaya Satchit. Sat Chit. Shutva Sandhi. Satyam. So there are actually many sandhis that apply here according to Paniniya Krama. Parantu Chutva Sandhi eva pradanaha. The main sandhi is Chutva Sandhi because that is how the Tavarga changes to Chavarga. Ataha Satchit iti vaktum shaknumaha. Chutva Sandhi iti vaktum shaknumaha. Uttama. Agre. Surya Mahodaya Bhavati. Here also many sandhis. First it starts with ut dayate, then jashvam, ud dayate, then shutum, ud dayate, ud dayate. Shtutvam. No, shutum. Tavarga. So ta da. Shtutvam. Satyam. Atra Shtutva Sandhi. The main sandhi is Shtutva Sandhi. So the thing you can do is Atra Uddayate astu. Atra na karomi. Atra Uddayate. Utta astu. Ekanisham. Kinchit brihat karomi. Uddayate. Kshamidam, dayate nasti, dayate. The reverse process. Utte dayate becomes Udde dayate due to Jashtva Sandhi becomes Ud dayate due to Shtutva Sandhi. Pradanaha Sandhi Shtutva Sandhi iti vaktum shaknumaha. So we can either write ud plus dayate or we can write ut dayate. Both are correct, so you don't need to worry. Both will eventually convert to uddayate. Astu. Dhanyavadah. Agrimam Priya Mahodaya Bhavati Kartum Shaknoti va? प्रयत्नं करोमि परिषत् कार्यं अत्र परिषद् कार्यम् इति भवति दकारस्य स्थाने दकारः आगच्छति जस्त्व सन्धि न जस्त्व नास्ति दकार अहं विस्मृतवती किं सन्धिः अस्ति अत्र क्षम्यताम् चर्त्व सन्धिः चर्त्व आं क्षम्यताम् चर्त्व सन्धिः so the just अस्तु अत्र परिषद् एवं किल परिषद् प्लस कार्यम् अत्र वयं द्रष्टुं शक्नुमः द ककार is a कर्कश व्यञ्जनम् it is a hard व्यञ्जनम् अतः दकारस्य स्थाने तकारः that the dakara also becomes hard अतः परिषत् कार्यम् and hard sandhi is chartva sandhi. Chartva sandhi. The soft sandhi is jashtva sandhi. महोदय धन्यवादः विस्मृतवती
अस्तु अस्तु चिन्ता नास्ति धन्यवादः तदर्थमेव वयम् एतम् अभ्यासं कुर्मः अस्तु अग्रे कुत्र इदानीम् अग्रे राम महोदय भवान् करोति वा महोदय उन्नयनम् अत्र उत् प्लस् नयनम् इति द्वौ पदौ स्तः अत्र उत् प्लस् नयनम् अस्ति चेत् अनुनासिकसन्धिः उत्तमम् उत्तमम् अनुनासिकसन्धिः बिकास् द परनिमित्तम् इस् अनुनासिक अतः तस्य अपि अनुनासिकवर्णः उत् उन्नयनम् उत्तमं धन्यवादः अग्रे नरेश महोदय अत्र महद् शः अत्र प्रथमतः महत् यश महत् योग यशः जस्त्व संधि अस्ति महद्यशः उत्तमं जस्त्व संधिः अस्ति महत् यशः बिकम्स् महद्यशः उत्तमं धन्यवादः शारदा महोदय भवत्याः क्रमः अग्रिमम् तस्मिन्नपि नमुडागमसन्धि पूर्वनिमित्तं ह्रस्वस्वर परनिमित्तं नकारः भवति नमुडागमसन्धि आम् सत्यम् अत्र परनिमित्तम् इति नास्ति स्थानी अस्ति नकारः in the place of the sthani there is an agama. The agama is also the nakara tasmin api uttamam धन्यवादः अस्तु अग्रे अनुराधा महोदय भवती करोति वा एतद्धि एतत् हि पूर्णसवर्ण परसवर्ण पूर्णसवर्णसन्धि पूर्वसवर्णसन्धिः उत्तमं धन्यवादः अस्तु तर्हि पुनः वेङ्कटरमण महोदय भवान् नवमं नवमं सच्चीलं सत् चीलं that is विकल्पेन भवति श्रुत्वं सत् सत् चीलं श्रुत्वं विकल्पेन चत्वम् अपि सत्यम् उत्तमम् उत्तमम् अत्र वस्तुतः सत् शीलं अस्तु इतोपि नियमाः सन्ति इनिशियली इट् बिकम्स् सद् प्लस् शीलं बिकम्स् सज् प्लस् शीलं तत्सर्वम् इदानीं मास्तु we will say it becomes such plus sheelam due to chutva sandhihi tadanantaram such plus sheelam due to chatva sandhihi antimam rupam asti so atra vibhajya you can write it as such plus sheelam, you can write it as sat plus sheelam, tadapi samyakeva, atava itopi, we can also write it as sad plus sheelam, tadapi samyak, and also this gets converted to saj plus sheelam. So there are so many steps. Any of this is okay, parantu prayaha sat plus sheelam atava sad plus sheelam etat samyak. अस्तु सच्शीलम् अस्तु इदानीं नरेश महोदय भवान् कृपया अन्तिमं करोतु
हरिं वन्दे अस्ति हरिं वन्दे हरिं प्रथम तु हरिं योग वन्दे अन्ते अत्र अनुनासिक संधि हरिं वन्दे न न न न अत्र सन्धेः विभजनम् एव करणीयं योजनं मास्तु so you only have to split it, you don't need to further join it. हरिं वन्दे हरिं वन्दे अनुस्वार सन्धिः अत्र अनुस्वारः आदेशरूपेण आगच्छति अनुस्वारः हरिं वन्दे उत्तमं धन्यवादः अस्तु एतत् कृतम् इदानीम् अग्रिमम् अभ्यासं कुर्मः इदानीं हेमा महोदय भवती find the odd one अस्तु odd one किम् अस्ति भवती प्रयत्नं करोतु प्रथमम् संग्रहः संस्कृतं संगतिः संदेशः संग्रहः संगतिः संदेशः संस्कृतं odd one उत्तमम् उत्तमम् संग्रहः संगतिः संदेशः कः सन्धिः I'm getting a little confused. चिन्तामस्ति अत्र अत्र एवं संयमः सन्नन्दति एवम् अत्र परसवर्णसन्धिः so it is very similar to Anunasika but here the paranimitam is any vargiya vyanjanam not just the Anunasika vyanjanam Anunasika okay the instinct tells me no but I don't know the reason tadeva mukyam you have to know the correct form instinctively. It does not matter whether you know the name of the sandhi or not. All this is invented by Maharshi Paninihi apicha itopi Vaiyakaranaha. Even without knowing this, people spoke the language before. So that is not the most important. Astu uttamam. Agre. Priya Mahodaya bhavati agrimam karotu kripya. दिगन्तः अजन्तः पतन्निव भवदपि अत्र पतन्निव odd one out अस्ति सर्वे दिक् अन्तः जस्त्वसन्धि सर्वदा जस्त्वसन्धि अस्ति पतन्निव इति नुमागमः अस्ति वा उत्तमम् उत्तमम् नमुडागमः अस्तु वस्तुतः संस्कृतम् इत्यपि व्यञ्जनसन्धिः एव सं प्लस कृतं becomes संस्कृतं but I don't know if there is a rule, if there is a name for such a sandhi and there are rules for it. तदनन्तरं वयं पश्यामः. अस्तु उत्तमम्. अग्रे सूर्या महोदय भवती अग्रिमं कृपया. कुर्वन्नेव असन् अपि पतन्निव भवानपि अत्र सन्धि एव नास्ति इति अहं चिन्तयामि. भवान् प्लस् अपि नो सन्धि देर्. नो सन्धि. अन्यत्र नमुडागमसन्धि. नमुडागमसन्धि. उत्तमम्. अस्तु धन्यवादः. अग्रे राम महोदय भवान् करोति वा? एकनिमिषं. भवान् अपि तत्र सन्धि नास्ति किल? सन्धि नास्ति. सन्धिः नास्ति. भवान् अपि न? भवान् अपि आम् तत्र सन्धिः नास्ति.
वर्णविकारः नास्ति सन्धिः नाम वर्णविकारः there has to be some change in the varna but it is not that अतः सन्धिः नास्ति तत् न तन्न तन्नाम तत् नाम तद्धनं तद्धनं तत् प्लस धनं तन् तत् प्लस नगरं इत्युक्ते तद्धनम् एव आडुन् इति चिन्तयामि अन्यत् अन्यान् सर्वान् अहं चिन्तयामि अनुनासिकसन्धिः इति अनुनासिकसन्धिः उत्तमं तद्धनं तत् प्लस धनं जष्ट्वसन्धिः उत्तमं जष्ट्वसन्धिः तद् धनम् उत्तमं धन्यवादः What is the difference between Anunasikam and Namudagamam? It is so confusing. Yes, yes. अस्तु नमुडागमे अत्र आगमः अस्ति क्षम्यताम् अत्र अस्तु क्षम्यताम् अत्र अस्तु कुर्वन् एव there is only one nakara but there is another nakara incoming आगमः अस्ति Okay. परन्तु अत्र तत् प्लस न the takara gets converted to nakara आदेशरूपेण That way we can find out. Okay. आमाम् अस्तु Thank you. अग्रे शारदा महोदय भवती करोतु कृपया सत्कीर्तिः सत्फलं सद्धरु सत्कर्म सद्धरु if they odd one out सत्कीर्तिः सद्कीर्तिः जत्वं भवति अनन्तरं शत्वं भवति am I right चर्त्वं सत्यं same as satphalam jatvam then chatvam अत्र एकनिमिषम् अत्र सत्कीर्तिः is actually sad plus कीर्तिः इति वक्तुं शक्नुमः अत्र चर्त्वसन्धिः you can see here the kakara is a harsh consonant so the dakara which is soft also becomes hard अस्तु अत्र सद् गुरुः अत्र कः सन्धिः Sadharu or Sadguru? What is that? Sadguruhu. Oh, Sadguru. Then it becomes Sadguru due to Jatvam. Satyam. Satguruhu. Atra Satguruhu becomes Sadguruhu. Kaha sandhihi atra? Jashtvam. Uttamam. Jashtva sandhihi. Uttamam. Astu Satkarma. That too is Chatvam. Last finally it becomes Chatvam. Chatvam. Uttamam. सत्यम् उत्तमं धन्यवादः अस्तु अन्तिमं अनुराधा महोदय भवती करोति वा शुद्धिः तद्धितं एतद्धि वाग्हीनः वाग्हीनः must be the odd one. No. That is Vag
Vakhinah, this is etat hi, this is tat hitam. So Shuddhihi is the odd one. Shuddhihi, I don't know how to split it. But the others are Purna Savarna Sandhi. Others are Purva Savarna. Uttama. Purva Savarna Sandhi. Uttama. Tad hitam etad hi Vaghinah. Etat sarvam. Parantu Shuddhihi katam vibhaktavyam aham na janami. I only know it as a single word. Parantu Shuddhihi. अस्तु न जानामि अस्तु पुस्तकस्य अन्ते किमपि दत्तमस्ति वा तत्र उत्तराणि सन्ति अथवा न उत्तराणि सन्ति अस्तु न दृश्यते ऑड अस्ति परन्तु शुद्धिः ऑड अस्ति कारणं किम् इति नास्ति न दत्तम् अस्तु उत्तमम् अग्रे वयं गच्छामः इदानीं नरेश महोदय भवान् अग्रिमम् अभ्यासम् आरम्भं करोतु write the appropriate fourth word. Balikas sapta Chatvam Kanya Shodasha Atra Shtut Shtutvam सम्यक् ष्टुत्वम् अत्र बालिका परन्तु न जानामि किमर्थम् अत्र ष्टुत्वं बालिका सप्त अत्र विसर्गसन्धि इति चिन्तयामि विसर्गसन्धिः एव किमर्थम् अत्र ष्टुत्वं तु नास्ति एव नो तवर्ग चेञ्जस् टु चवर्ग नो सकार चेञ्जस् टु शकार अतः किमर्थं ष्टुत्वम् इति न जानामि परन्तु अत्र कन्या षोडश अत्र कन्याः कन्यास् इति चिन्तयतु कन्यास् षोडश so in the visarga sandhi always we treat the visarga as sakara because in the paniniya krama initially it is sakara astu and then shtutva kanyash shodasha shtutvam asti tamam धन्यवादः अग्रे वेंकटरामन महोदय भवान् कृपया करोतु रामं वन्दे अनुनासिकसन्धि तल्लयः परसवर्ण उत्तमम् उत्तमं परसवर्णसन्धिः अस्तु अत्र तोर्लि इति there's a difference अस्तु अत्र परसवर्णसन्धिः इति तोर्लि भवान् उक्तवान् आम् आम् सत्यम् एकनिमिषम् अत्र तत् लीनः तल्लीनः अस्तु अस्तु तर्हि तोर्लि इति यत् वयं पठितवन्तः तथा एव परन्तु so in the case of anunasika sandhihi
Anunasika Sandhi. Sorry, in the case of Parasavarna Sandhi, atra when there is lakara, you get the Sanunasika lakara as the adesha. So the Sanunasika lakara. So talla becomes tatra the Sanunasika kaha lakaraha agachati. Totally also is same. Ham chintayami pratamam अस्तु अहं चिन्तयामि वस्तुतः तोर्लि इति अनुनासि परसवर्ण सन्धौ निबद्धम् अस्ति I think it is a part of परसवर्ण सन्धि अतः एतद् वयं निष्कासयामः अहं किञ्चित् in our book the page 58 it is written it is included in that Parasavarna so it is coming in our syllabus that it is written rule 1-2 when Padanta was Tavargaha led followed by Lakaraha, suitable Lakaraha replaces the Tavarga. अस्तु परन्तु अत्र तु अनुनासिक लकार न आगतः अतः अहं चिन्तयामि तोर्लि अस्ति न तु परसवर्ण तोर्लि अस्तु परन्तु अस्तु अस्माकं पुस्तके तोर्लि इति पृथक् न दत्तम् अस्ति परन्तु परस्वर्ण तत्र अनुनासिक लकार आगतः अत्र तु अनुनासिक लकार नास्ति नास्ति आं सत्यं सत्यम् अत्र चन्द्रबिन्दुः नास्ति चन्द्रबिन्दुः नास्ति I think it should be that because otherwise this sandhi I mean the totally is not explicitly given in our textbook अतः अस्तु परसवर्ण सन्धिः इत्येव वक्तुं शक्नुमः but in the rule 2 it is written padante tavargah lakarah is suitable अस्तु अस्तु तत् प्लस् लयः तल्लयः अस्तु उत्तमम् अत्र पेज् नम्बर् 57 इत्यत्र दत्तमस्ति पदान्त विद्वान् लिखति अस्तु अस्तु तर्हि एतदपि परसवर्णसन्धिः इति चिन्तयन्तु it looks like they have included the totally as part of this अस्तु अग्रे शारदा महोदय भवती करोतु कृपया कुत्र षण्मुखः is it पूर्वसवर्ण सन्धि no पूर्वसवर्ण is the ha tat plus hitam becomes tadhitam परसवर्ण then is it no अत्र अनुनासिक सन्धिः so the anunasika sandhi is similar to parasavarna parantu paranimittam asti anunasikah so if the paranimittam is fifth letter tarhi anunasika sandhi iti uchyate shash mukah chinta mastu षट्मुखः then षड्मुखः then षण्मुखः is it उत्तमं सत्यं जष्ट्रसन्धेः कारणात् प्रथमं षष्मुखः becomes षड्मुखः तदनन्तरं अस्तु due to चर्त्वम् it even becomes षट्मुखः तदनन्तरं षण्मुखः अतः भवन्तः किमपि लेखितुं शक्नुवन्ति प्रायः षड्मुखः इति अत्र लिख्यते अस्तु उत्तमं परन्तु अत्र किम् अनुनासिक सन्धिः उत्तमम् अग्रिमं सूर्या महोदय अस्मत् पुत्रः चर्त्वसन्धिः रुदन्नागतः रुदन् प्लस् आगतः रुदन्नागतः ngमुडागमसन्धि
न रुदन् रुदन् आगमनम् आगतः आगच्छति। अस्तु अस्तु रुदन् आगतः नकारः नकारः आगच्छति आगच्छति। अस्तु अतः नमुडागमसन्धिः उत्तमम् आगमनरूपेण आगच्छति, रुदन् नागतः। रुदन् आगतः उत्तमं धन्यवादः। अस्तु अग्रिमं प्रिया महोदय भवती करोतु। तत् फलम्, अत्र तद् फलमस्ति, दकारस्य स्थाने तकारः आगच्छति, ततः कर्कषव्यञ्जन अस्तु सम्यक्। कर्कषव्यञ्जनम् अस्ति चेत् चर्त्वसन्धिः अस्ति। चर्त्वसन्धिः तद् फलं बिकम्स् तत् फलम् उत्तमम्। अस्तु अग्रे अस्तु इतोपि अभ्यासद्वयमस्ति। राम महोदय भवान् एतत् करोति वा आरभताम्। उत् प्लस् चलनम् उच्चलनम् इति श्चुत्वम् इति चिन्तयामि। सत्यं श्चुत्वं तवर्ग चेञ्जस् टु चवर्ग। उत्तमं धन्यवादः। अनन्तरं भवानेव उत् प्लस् हविः उद्धविः पूर्वसवर्णम् अपसवर्णसन्धि इति चिन्तयामि। उत् प्लस् हविः प्रथमे जषत्वप्रयोगेण उद् प्लस् हविः, तदनन्तरं परसवर्णस्य प्रयोगेण उद्धविः इति। उत्तमं धन्यवादः। अस्तु प्रथमं जष्ट्वम् अनन्तरं पूर्वसवर्णसन्धिः। परन्तु पूर्वसवर्णसन्धिः इत्येव वयं लिखामः। दिस् जष्ट्वं seems to be forgotten by in the answer. चिन्ता मास्तु। धन्यवादः। अनुराधा महोदय भवती अग्रिमम्। उच्छ्वासः उच्छ्वासः तकारस्य स्थाने चकारः। फर्स्ट इट will become उद्धश्वासः, then उज्जश्वासः, उच्छ्वासः, उच्छ्वासः उत्तमं सम्यक्। उच्छ्वासः and then it will become उच्छ्वासः. चत्वं will happen. चत्वमपि भवेत्, चत्वमपि भवेत्. So it can be उच्छ्वासः अथवा उच्छ्वासः उच्छ्वासः। अस्तु प्रायः अत्र एतदेव। So you can write चत्वसन्धिः। चत्वसन्धिः इति। अस्तु परन्तु प्रायः किमर्थं विकल्पः सन्धिः। विकल्पसन्धिः। So it can be either उच्छ्वासः अथवा उच्छ्वासः। अत्र विकल्पेन क्रियते। अस्माकं पुस्तके किम् उत्तरं दत्तमस्ति इति न जानामि। अहं चिन्तयामि प्रायः उच्छ्वासः एव कृतः। एकनिमिषम्। न उच्छ्वासः इत्येव दत्तं। सो चत्वसन्धिः सम्यक् एव। So they don't stop at श्चुत्वं, they also do the चत्वम्। अस्तु अग्रे भवती एव करोतु। उद्घर्षणं. So then it is उद्घर्षणं because of justvam. After that what happens? Udgarshanam, nothing happens, I think, because तावदेव justvam alone, Udgarshanam.
उद्घर्षणं उद्घर्षणम् अत्र घ एव अस्ति। अस्तु, धन्यवादः। अग्रे शारदा महोदय, भवती अग्रिमद्वयं करोतु। उद्डङ्कनम्, उद्डङ्कनं, then उड्डङ्कनम्। उड्डङ्कनं पूर्वं झस्वं भवति, अनन्तरं ष्टुत्वं भवति। सम्यक्। अतः अत्र एकनिमिषम्। उद्डङ्कनम् अनन्तरं ष्टुत्वं किं भवति अत्र उड्डङ्कनम् अनन्तरं चर्त्वं उड्डङ्कनम् एवं उड्डङ्कनम् इति अन्तिमं रूपं भवति। अस्तु, उट्टङ्कनम्। अत्र अस्तु, प्रधानः सन्धिः अस्ति ष्टुत्वसन्धिः। अतः ष्टुत्वम् इति वयं लिखामः। ष्टुत्वसन्धिः एव। So actually the way they do this in the Shiksha book is directly the tavarga gets converted to tavarga iti. The uttankana atra they consider there is no justvam, nothing else. They just directly change this tavarga to tavarga and say it is Shtutva Sandhihi. Tadapi सम्यक् एव, परन्तु पाणिनीयक्रमेण एवं नास्ति. In पाणिनीयक्रम you follow all of these steps to get the final answer. In Shiksha Pustakam they have directly said it is Shtutvam. अतः वयं तथा लिखामः. अस्तु, अस्तु, भवती एव अग्रिमं करोतु। शारदा महोदय, ध्वनि next one. आम्, अग्रिमं वणिक् हसति। वणिक् हसति, वणिक् जक्ष्वं भवति, वणिक् हसति। पूर्वसवर्णसन्धि भवति वणिक् घसति। उत्तमं, पूर्वसवर्णसन्धिः वणिक् घसति। उत्तमं, धन्यवादः। सूर्या महोदय, भवती। वणिक् धावति, वणिक् धावति, जश्वं। जष्ट्वं। तदनन्तरं किमपि अस्ति वा न जानामि। तावदेव किल, जष्ट्वं तावदेव, वणिक् धावति। आम्, जष्ट्वं, सम्यक्, तावदेव। अनन्तरं वणिक् नाम जश्वम्, अनन्तरं अनुनासिकसन्धि वणिक्। अनुनासिकसन्धिः पञ्चमवर्ण वणिक् नाम। सत्यम्, अत्र पश्यामि। अत्र वणिक् किम् अस्ति अत्र, वणिक् नाम becomes वणिक् नाम जष्ट्वं। जष्ट्वं, तदनन्तरं वणिक्
नेग गकारः पञ्चमवर्णः अनुनासिक वणिङ् नाम अनु अनु अनुनासिक अनुनासिक सन्धिः उत्तमं धन्यवादः वणिङ् नाम अस्तु धन्यवादः इदानीं अनुराधा महोदय भवती समापयतु कृपया वणिक् शङ्करः can't think of anything. अस्तु तर्हि भवती एवं चिन्तयतु वणिग् प्लस् शङ्करः किं भवति चर्त्वं भवति चर्त्वं भवति वणिक् शङ्करः अस्तु उत्तमम् अत्र चर्त्वं बिकास् शकार इस् अ हार्ड कान्सोनेंट अतः द गकार which is soft also becomes hard वणिक् शङ्करः उत्तमम् अस्तु अन्तिमं वणिक् करोति so it's the same वणिक् करोति वणिग् करोति इति चिन्तयामः वणिग् करोति becomes वणिक् करोति एवम् एतदपि चर्त्वम् अस्तु उत्तमम् एकनिमिषं पुस्तके अपि पश्यामि ओ अस्तु अस्तु एतत् सम्यक् चर्त्वम् अत्र किं लिखितमस्ति अस्तु एतस्मात् अनन्तरं किं कर्तुं शक्नुमः वणिक् शङ्करः अस्तु वणिक् शङ्करः शकारस्य स्थाने छकारः आदेशरूपेण आगच्छेत् यतः तत्र स्वरः यर लव इति शकारस्य अनन्तरम् अस्तु तर्हि अत्र वणिक् शङ्करः एवं चत्वम् इति दत्तमस्ति अस्तु उत्तमं तर्हि भवन्तः किं कुर्वन्तु कृपया अन्तिमम् अभ्यासं गृहपाठरूपेण कुर्वन्तु मैच द फॉलोइंग इति तोलनं भवन्तः कृपया गृहपाठरूपेण कुर्वन्तु अत्र प्रश्नाः सन्ति चेत् कृपया अग्रिमे वर्गे चर्चां कुर्मः अस्तु इदानीं समापयामः अग्रिमवर्गात् नूतनं किमपि विषयं प्रविशामः अस्तु इदानीं मङ्गलश्लोकं वदामि तदनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरिः ओम् गुरुभ्यो नमः अस्तु धन्यवादाः सर्वेभ्यः धन्यवादः पुनर्मिलामः अग्रिमे वर्गे मिलामः धन्यवादः धन्यवाद महोदय।